अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 23 श्लोकास् 1 to 20। अथ त्रयोविंशोऽध्यायः। मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वी पतिम् इंगितकोविदा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुं विस्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भो विसृज्य कामं दम्भं च द्वेषं लोभमघं मदम् अप्रमत्तोद्यता नित्यं तेजीयां सम्मतोषयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रताम् दैवाद्गरीयसः पत्युः आशासानां महाशिशः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेम गद्गदया वाच पीडितः कृपया ब्रवीत्। कर्दम उवाच तुष्टोऽहमद्य तव मानविमानदायाः शुश्रूषया परमया परया च भक्त्या यो देहिनाम् अयमतीव सुहृत्स्वदेहो नावेक्षितः समुचितः क्षपितुं मदर्थे ये मे स्वधर्मनिरतस्य तपःसमाधि विद्यात्मयोगविजिता भगवत्प्रसादाः तानेव ते मदनुसेवनयावरुद्धान् दृष्टिं प्रपश्य वितरामि अभयानशोकान् अन्ये पुनर्भगवतो भ्रुव उद्विजृम्भ विभ्रंशितार्थरचनाः किमुरुक्रमस्य सिद्धासि भुङ्क्ष्व विभवान् निजधर्मदोहान् दिव्यान्नरैर्दुरधिगान् नृपविक्रियाभिः एवं ब्रुवाणाम् अबलाखिलयोगमाया विद्या विचक्षणमवेक्ष्य गताधिरासीत् सम्प्रश्रय प्रणयविह्वलया गिरेशत् व्रीडावलोकविलसत् हसिताननाः। देवहूतिरुवाच राद्धं बत द्विजवृषैतद् अमोघयोगमायाधिपे त्वयि विभो तदवैमि भर्तः यस्तेऽभ्यधायि समयः सकृदङ्गसङ्गो भूयाद्गरीयसि गुणः प्रसवः सतीनां तत्रेति कृत्यमुपशिक्ष्य यथोपदेशं येनैष मे कर्षितो अतिरिरंसयात्मा सिद्ध्येत ते कृतमनोभवधर्षिताया दीनस्तदीश भवनं सदृशं विचक्ष्व। मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्धमो योगमास्थितः विमानं कामगं क्षत्तः तर्ह्येवाविरचीकरत् सर्वकामदुघं दिव्यं सर्वरत्नसमन्वितं सर्वर्द्युपचयोदर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिः पताकाभिः विचित्राभिरलङ्कृतं स्रग्भिर्विचित्रमाल्याभिः मञ्जुषिञ्जत्षडङ्घ्रिभिः दुकूलक्षौमकौशेयैः
नानावस्त्रैर्विराजितम् उपर्युपरि विन्यस्तनिलयेषु पृथक् पृथक् क्षिप्तैः कशिपुभिः कान्तं पर्यङ्कव्यजनासनैः तत्र तत्र विनिक्षिप्त नानाशिल्पोपशोभितं महामरकतस्थल्या जुष्टं विद्रुमवेदिभिः द्वासु विद्रुमदेहल्या भातं वज्रकवाटवत् शिखरेष्विन्द्रनीलेषु हेमकुम्भैरधिश्रितं चक्षुष्मत्पद्मरागाग्र्यैः वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैः महार्हैर्हेमतोरणैः हंसपारावतव्रातैः तत्र तत्र निकूजितं कृत्रिमान् मन्यमानैः स्वान् अधिरुह्याधिरुह्य च। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 23 श्लोकास् 21 to 40। विहारस्थानविश्राम संवेशप्राङ्गणाजिरैः यथोपजोषं रचितैः विस्मापनमिवात्मनः ईदृग्गृहं तत्पश्यन्तीं नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञः प्रावोचत् कर्दमस्वयं निमज्ज्यास्मिन् हरदे भीरु विमानमिदमारुह इदं शुक्लकृतं तीर्थम् आशिषां यापकं नृणाम् सा तद्भर्तुः समादाय वचः कुवलयेक्षणा सरजं बिभ्रती वासो वेणीभूतांश्च मूर्धजान् अङ्गञ्च मलपङ्केन सञ्छन्नं शबलस्तनम् आविवेश सरस्वत्याः सरः शिवजलाशयं सान्तः सरसि वेश्मस्थाः शतानि दशकन्यकाः सर्वाः किशोरवयसो ददर्शोत्पलगन्धयः तां दृष्ट्वा सहसोत्थाय प्रोचुः प्राञ्जलयस्त्रियः वयं कर्मकरीस्तुभ्यं शाधिनः करवाम किम् स्नानेन तां महार्हेण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने ददुरस्यै च मानदाः भूषणानि परार्घ्यानि वरीयांसि द्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृतासवम् अथादर्शे समात्मानं स्रग्विणं विरजाम्बरं विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानितं स्नातं कृतशिरस्नानं सर्वाभरणभूषितं निष्कग्रीवं वलयिनं कूजत्काञ्चननूपुरम् श्रोण्योरद्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हरेण च महार्हेण रुचकेन च भूषितं सुदता सुभ्रुवा श्लक्ष्णा स्निग्धापाङ्गेन चक्षुषा पद्मकोशस्पृधा नीलैः अलकैश्च लसन्मुखम् यदा सस्मारऋषभं ऋषीणां दयितं पतिं तत्र चास्ते सहस्त्रीभिः यत्रास्ते स प्रजापतिः भर्तुः पुरस्तादात्मानं स्त्रीसहस्रवृतं तदा निशाम्य तद्योगगतिं
संशयं प्रत्यपद्यत सतां कृतमलस्नानां बिभ्राजन्तीम् अपूर्ववत् आत्मनो बिभ्रतीं रूपं संवीतरुचिरस्तनीं विद्याधरी सहस्रेण सेव्यमानां सुवाससं जातभावो विमानं तत् आरोहयदमित्रहन् तस्मिन्नलुप्तमहिमा प्रिययानुरक्तो विद्याधरीभिरुपचीर्णवपूर्विमाने बभ्राज उत्कच कुमुद्गणवान् अपीच्य ताराभिरावृत इवोडुपतिर्नभस्तः तेनाष्टलोकपविहारकुलाचलेन्द्रद्रोणीष्वनङ्गसखमारुतसौभगासु सिद्धैर्नुतो द्युधुनिपातशिवस्वनासु रेमे चिरं धनदवल्ललनावरूथिः वैश्रम्भके सुरसने नन्दने पुष्पभद्रके मानसे चैत्ररथ्ये च सरेमे रामया रतः। अथ श्रीमद्भागवतमहापुराणं तृतीयस्कन्धम् अध्यायं 23 श्लोकास् 41 to 57। भ्राजिष्णुना विमानेन कामगेन महीयसा वैमानिकानत्यशेत चरन् लोकान् यथानिलः किं दुरापादनं तेषां पुंसामुद्दामचेतसां यैराश्रितस्तीर्थपदः चरणो व्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्न्यै यावान् स्वसंस्थया बह्वाश्चर्यं महायोगी स्वाश्रमायन्यवर्तत विभज्य नवधात्मानं मानवीं सुरतोत्सुकां रामां निरमयन् रेमे वर्षपूगान् मुहूर्तवत् तस्मिन् विमान उत्कृष्टां शय्यां रतिकरीं श्रिता न चाबुध्यत तं कालं पत्यापीच्येन सङ्गता एवं योगानुभावेन दम्पत्यो रममाणयोः शतं व्यतीयुः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्त्वां भावयन्नात्मनात्मवित् नोधा विधाय रूपं स्वं सर्वसङ्कल्पविद्विभुः अतः सा सुषुवे सद्यो देवहूतिस्त्रियः प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्योषति सती स्मयमान विक्लवेन हृदयेन विदूयता लिखन्त्यधोमुखी भूमिं पदानखमणिश्रिया उवाच ललितां वाचं निरुध्याश्रुकलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यम् उपोवाह प्रतिश्रुतम् अथापि मे प्रपन्नाया अभयं दातुमर्हसि ब्रह्मन् दुहितृभिस्तुभ्यं विमृग्याः पतयः समाः कश्चित् स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम् एतावतालं कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सज्जन्त्या
प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतेर्हेतुः असत्सु विहितो धिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते नेह यत्कर्मधर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः साहं भगवतो नूनं वञ्चिता मायया दृढं यत्त्वां विमुक्तिदं प्राप्य न मुमुक्ष्येय बन्धनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्यान त्रयोविंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।